स्वामिना स्वस्तिमन्त्रादादत्याः सबलाः सन्ति महान् सोऽनुगृह्णन्तो भगवता देवदेवोत्तमस्य देवताः सार्वभौमस्य अखिलाण्डकोटिब्रह्माण्डनायकस्य सिद्ध्यविद्याकरणगन्धर्वकीकिन्नरादि महाचरितस्य कैलासनाथस्य सिद्धबुद्धि वल्लभाम्बासमेत श्रीवरसिद्धिविनायकस्वामि महागणाधिपतये नमः। नित्योत्सव पक्षोत्सव मासोत्सवादि महागणपति सप्ताह महोत्सव महावैभव महामङ्गलकर्मणि सर्वं सौन्दर्यं भूयात् भवन्तो महान्त प्रार्थयन्तो सर्वेषां ग्रामनिवासीनाम् अशेषभक्तजनानां च आगतानाम् अनागतानां मार्गमध्यस्थितानाम् आस्तिकभक्तजनानां च क्षेमस्थैर्याधैर्यविजयवीर्य अभयायुरायुरारोग्यैश्वर्याभिवृद्धिः समस्ततरुणातरुणीनां तद्विद्या सद्बुद्धिप्राप्तिद्वारा सकलविद्या परिपूर्णता सिद्धिः सिद्धिबुद्धि समेत महागणपति अनुग्रह प्रसाद सिद्धिः लक्ष्मी गणपति अनुग्रह प्रसादेन विवाह प्रतिबंधक दोष निवारण द्वारा पाणिग्रहण योग्यता सिद्धिः उच्छिष्ट महागणपति अनुग्रह प्रसादेन संतान प्रतिबंधक दोष निवारण द्वारा सत्संतान पुत्राभिवृद्धिः शरीरे वर्तमान मत्तिष्यमान बाधमान बाधयिष्यमान नानाविध रोगबाधा निवारणार्थे श्री लक्ष्मी गणपति अनुग्रह प्रसादेन आरोग्यता सिद्धिः अलक्ष्मी परिहार द्वारा धनकनक मनुस्वाहनादि कोटि कोटि धनलाभ अष्टैश्वर्य प्राप्त्यर्थे विजयलक्ष्मी सिद्धलक्ष्मी विजयवल्ली अंबिका समेत श्री वल्लभाम्बा महागणपति सर्वं सान्निध्यम् अनुग्रहं भूयात् भवन्तो महान्त प्रार्थयन्तो। अस्मिन् ग्रामे राष्ट्रे नगरे ग्रामे च व्याधि दुर्भिक्षा इति बाधा अनावृष्टि क्षामडामरादि अग्निभया चोरभया व्याधिभया अम्बुभयादि समस्तविध भयभीत दोष निवारण द्वारा सर्वे नदीनदाः तदाकाः जल परिपूर्णता सिद्धि द्वारा काले काले पुष्कलावर्तकादिवेगाः सद्यः सुदृष्टिभूयात् भवन्तो महान्तो अनुगृह्णन्तो। ब्रह्मक्षेत्र वैद्यशूद्राणां चातुर्वर्णानां च क्षेमस्थैर्यधैर्यविजयवीर्य अभयायुरारोग्यैश्वर्यावृद्धिर्भूयात् भवन्तो महान्तो अनुगृह्णन्तो। सर्वे जनाः सुखिनो भवन्तु। समस्तसन्मङ्गलानि भवन्तु। सर्वं महानिराजने विनियोगः। Thank you. ओम न चोरभयं न च सर्पभयं न च व्याघ्रभयं न च मृत्युभयं यस्यापमृत्युर्न च मृत्युः सर्वं लभते सर्वं जयति। స్వామి వారికి ఇప్పుడు మహానీరాజనం. వల్లభాంబ సమేత మహాగణపతి సప్తాహ మహోత్సవం గత 13 సంవత్సరాల నుండి హిందూపురం పట్టణ ప్రజలు మరియు చుట్టుపక్క భక్త గణపతి భక్తాదులు మరియు భక్తాదులందరూ కూడా సహాయ సహకారంతో వైభవోపేతంగా స్వామివారి గణపతి ఉత్సవాలు 13 సంవత్సరాలు ఇదే స్థలంలో జరుపుతున్నాం. ఈరోజు 14వ సంవత్సర వార్షికోత్సవం సందర్భంగా స్వామివారికి వరసిద్ధి వినాయక స్వామి వ్రతం, ఇప్పుడు మహానీరాజనం. ప్రతిరోజు అర్చనా కైంకర్యం ఉంటుంది. గురువారం 21వ తారీఖు రాత్రి 6:30 గంటల గోధూళి లగ్నంలో సిద్ధిబుద్ధి సమేత మహాగణపతి వార్షిక కళ్యాణోత్సవం కైంకర్యం జరుగుతుంది. భక్తాలందరూ కూడా ప్రతి ఒక్క కైంకర్యానికి చేసి ఆ వల్లభాంబ సమేత మహాగణపతి పూర్ణానుగ్రహానికి పాత్రలు కావాల్సిందిగా కోరుచున్నాము. ఓం సోమోవాయేతస్య రాజ్యమాదత్యే యో రాజా సంరాజ్యో భాగో మే నయజతే దేవదుమా మేతాని అభిగుంసి భవంతి ఏతావంతో why దేవానాగం సమాః తయేవాస్మై భవాన్ దయచ్చంతి తయేనం పునః రాజ్యాయ దేవదో రాజా భవతి ఐంద్రాగ్రమధారితో సర్వాభ్యో వాయేజ దేవతాభ్యో జ్యోతి జ్యోతిహోత్రం జ్యోతి యథా ఖలు why ధేనుం దేశే దర్పయతి ఏవమగ్నిహోత్రం యజమానం దర్పయతి తృప్యతి ప్రజయా పశుభిః యజువర్గం లోకం జానాతి పశ్యతి పుత్రం పశ్యతి పౌత్రం ప్రజయా పశుభిర్మిథునై జాయతే యస్సైవం విదుషోऽగ్నిహోత్రం జిహ్వతి యబుచైనమేవం వేద. హర నమః పార్వతీ పతయే హర హర మహాదేవ. సిద్ధిబుద్ధి జగదమేత మహాగణపతి మాతారవింద గోవింద ఇందిరారమణ గోవింద లక్ష్మీరమణ గోవింద.